फोर्थ श्लोक वर्ड्स फर्स्ट नाना छिद्र नाना छिद्र घटोदर घटोदर स्थित स्थित महा महा दीप प्रभा दीप प्रभा भास्वरम भास्वरम फुल विल जॉइन नाना छिद्र घटोदर स्थित महा दीप भास्वरं नानाच्छिद्रघटोदरस्थितमहादीपप्रभास्वरं यस्य तु यस्य तु चक्षुरादिकरणद्वारा चक्षुरादिकरणद्वारास्पन्दते बहिस्पन्दते ज्ञानं यस्य तु चक्षुरादिकरणद्वारा बहिस्पन्दते ज्ञानं यस्य तु चक्षुरादिकरणद्वारा बहिस्पन्दते जानामीति जानामीति तमेव तमेव भान्तमनुभात्येतत्समस्तं जगत् भात्येतत् समस्तं जगत् तस्मै श्रीगुरुमूर्तये तस्मै श्रीगुरुमूर्तये इदं। इदं। श्री श्रीदक्षिणा नानाच्छिद्रघटोदरस्थितमहादीपप्रभाभास्वरम् नानाच्छिद्रघटोदरस्थितमहादीपप्रभाभास्वरम् ज्ञानं यस्य तु चक्षुरादिकरणद्वारा बहिस्पन्दते ज्ञानं यस्य तु चक्षुरादिकरणद्वारा बहिस्पन्दते जानामीति तमेव तत्समस्तं जगत् जानामीति तमेव भान्तमनुभातेतत् समस्तं जगत् तस्मै श्रीगुरुमूर्तये नम इदम् तस्मै श्रीगुरुमूर्तये नम इदम् श्री दक्षिणामूर्तये श्री दक्षिणामूर्तये फुल् श्लोकः नानाच्छिद्रघटोदरस्थितमहादीप प्रभास्वरम् ज्ञानं यस्य तु चक्षुरादिकरणद्वारा बहिस्पन्दते जानामीति तमेव भान्तमनुभात्येतत्समस्तं जगत् तस्मै श्रीगुरुमूर्तये नम इदम् श्रीदक्षिणामूर्तये तस्मै श्रीगुरुमूर्तये नम इदम् श्रीदक्षिणामूर्तये